सीतापदे राम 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 सीता लक्ष्मण श्री रामनाम संकीर्तन की जय। सीता लक्ष्मण भरत शत्रुघ्न हनुमत समेत श्री रामचंद्र परब्रह्मणे नमः। போன அத்தியாயத்தில் வந்து நம்ம 6வது சர்க்கத்தோட பூர்த்தி பண்ணோம். 7வது சர்க்கத்தை அப்படியே பார்க்கலாம். ஸ்ரீமத் வால்மீகி ராமாயணே சுந்தரகாண்டே சப்தம சர்க்கः புஷ்பக தர்சனம் சபேஷ்மஜாலம் பலவான் ததர்ச வியாசக்த வைதில்ய சுவர்ணஜாலம் யதா மகத்பிராவృషి மேகஜாலம் வித்யத்பினத்தம் சவிஹங்கஜாலம் निवेशनानां विविधाश्च शालाः प्रधानसङ्गायुधचापशालाः मनोहराश्चापि पुनर्विशाला तदर्श वेश्मात्रिशुचन्द्रशालाः गृहाणि नाना वसुराज्यदानि देवासुरैश्चापि सुपूजितानि सर्वस्य दोषैः परिवर्जितानि कविर्तदर्श स्वबलार्जितानि तानि प्रयत्नाभिरासमाहितानि मयेन साक्षादिव निर्मितानि महीदले सर्वगुणोत्तराणि तदर्शलङ्गाधिपतिर्गृहाणि तदो तदर्शोच्युतमेघरूपं मनोहरं काञ्चनचारुरूपं रक्षो अधिपस्यात्म बलानुरूपं गृहोत्तमं ह्यप्रतिरूपरूपं महीतले स्वर्गमिव प्रकीर्णं श्रियाज्वलन्तं बहुरत्नकीर्णं नानादरूणां कुसुमावकीर्णं गिरेरिवाक्रं रजसावकीर्णं नारी प्रवेगन इव दीप्यमानं तदिर्भिरम्बोध पदच्यमानं हंसप्रवेगेन इव वाह्यमानं श्रियायुधं के सुकृतां विमानं यदा नभक्रं बहुधादुचित्रं यदा नभश्च ग्रहचन्द्रचित्रं तदर्शयुक्तिकृतं मेघचित्रं विमानरत्नं बहुरत्नचित्रं महीकृता पर्वतराजपूर्णा शैलाकृता वृक्षविधानपूर्णा वृक्षाकृताः पुष्पविधानपूर्णः पुष्पं कृतं केचरपत्रपूर्णं कृतानि वेश्मानि च पाण्डराणि तथा सुपुष्पाण्यपि पुष्कराणि पुनश्च पद्मानि सकेसराणि धन्यानि चित्राणि यदा वनानि पुष्पाह्वयं नाम विराजमानं रत्नप्रभाविश्च विघूर्णमानं वेश्मोत्तमानाम् अभिचोच्यमानं महाकविस्तत्र महाभिमानं तदाश्च वैदुर्यमयाभिहङ्गा रूप्यप्रवालश्च यदाभिहङ्गः चित्रास्य नाना वसतिर्भुजङ्गा जात्यानुरूपा स्फुरगा सुभङ्गाः प्रवालजाम्बूनदपुष्पवक्षः सलीलमावर्जितनिजिह्मवक्षः कामस्य साक्षादिवभान्तिवक्षः तदाभिहङ्गा सुमुगा सुभक्षः नियुज्यमानस्तु गजा सुहस्तः सकेसराश्चोद्बलपत्रहस्तः बभूव देवी च कृता सुहस्ता लक्ष्मीस्तदा पत्मिहस्ता यदीव तद्गृहम् अभिगम्य शोभनं सविस्मयो नवं व्यवचार शोभनं पुनश्च तत्परम सुगन्धिसुन्दरं हिमात्यये नवमिवचारगन्धरं तदत्सदां कविरभिवद्यपूजितां चरन्तपुरीं रसमुखा बाहुपालिताम् अदृश्यतां जनकसुधां सुपूजितां सुदुःखितं परिगुणवेगनिर्जिताम् अतस्तदा बहुविधभावितात्मनः हृदात्मनो जनकसुधां सुवत्मनः अवस्युदो अवपत्त अधिदुःखितं मनः सुचक्षुषप्रविचरदो महात्मनः इत्याशि श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रकाव्ये संहितायां सुन्दरकाण्डे पुष्पकदर्शनं नाम सप्तमसर्गः। श्री हरे नमः श्री हरे नमः श्री हरे नमः जानिकान्तस्मरणं जय जय राम राम। अष्टमसर्गः पुष्पक अनुवर्णनं सदस्य मध्ये भवनस्य संस्थितं महत् विमानं बहुरत्नविचित्रितं
प्रदत्तजाम्बूनगजालकृत्रिमं तदर्सवीरपवनात्मजकविः तदा अप्रमेयप्रतिकारकृत्रिमं कृतं स्वयं सात्विधि विश्वकर्मणा दिवं गदं वाय पदे प्रतिष्ठितं वराजदादित्यपदस्य लक्ष्मणवत् न तत्र किञ्चिन्न कृतं प्रयत्नतो न तत्र किञ्चिन्न महार्करत्नवत् तदे विशेषा नियता सुरेष्वपि न तत्र किञ्चिन्न महाविशेषवत् तव समाधान पराक्रमार्जितं मनः समाधान विचारचारिणम् अनेक संस्थान विशेष निर्मितं तदस्तुल्य विशेष दर्शनं मनः समादाय तु शीघ्रगामिनं पुरावरं मारुततुल्यगामिनं महात्मनं पुण्यकृतां महत्तिनां यशस्विनाम् अक्रियम् उदामिवाळयम् विशेषमालम्प्य विशेषसंस्थितं विचित्रकूटं बहुकूटमण्डितं मनोभिरामं शरदिन्दुनिर्मलं विचित्रकूटं शिखरं गिरेर्यदा वहन्तियं कुण्डलशोभिदानन महाशना व्योमचरा निशाचराः वित्रस्तविशाललोचना महाजवाभूतघना सहस्रशः वसन्तपुष्पोद्गरं चारुदर्शनं वसन्तमासादवीकान्तदर्शनं सपुष्पकं तत्र विमानमुत्तमं तदर्श तत्पाणरवीरसत्तमः इत्यस्य श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रयां संहितायां सुन्दरकाण्डे पुष्पकानुवर्णनं नाम अष्टमसर्गः 9வது सर्गं नवमसर्गः सङ्कुलादपुरं तस्यालयपरिष्टस्य मध्ये विपुलमायतं तदर्श भवनश्रेष्ठं हनुमान्मारुतात्मजः अर्थयोजनविस्तीर्णम् आयतं योजनं हि दत्ते भवनं राक्षसेन्द्रस्य बहुप्रासादसङ्कुलं मार्गमाणस्तु वैदेहीं श्रीरामायतलोचनां सर्वदा परिचक्राम हनुमान् हरिसूदनः उत्तमं राक्षसावासं हनुमानवलोकयन् आससादादलक्ष्मीवान् राक्षसेन्द्रनिवेशनं चतुर्विषणित्रिविषाणिस्तथैव च परिक्षिप्तम् असंवादं रक्ष्यमाणम् उदायुधैः राक्षसीभिश्च पत्नीभिः रावणस्य निवेशनम् आहृदाभिश्च विक्रम्य राजकन्याभिरावृतं तन्नक्रमकराकीर्णं तिमिङ्गलचषाकुलं वायुवेगसमादूतं पन्नगैर्दिवसागरं या हि वैश्रवणे लक्ष्मीः या चेन्द्रे हरिवाहने सा रावणगृहे सर्वा नित्यमेव अणवायिनी या च राज्ञा कुबेरस्य यमस्य वर्णस्य च तादृशी तद्विशिष्टा वा वृत्तिरक्षो गृहेष्विह तस्य हर्म्यस्य मध्यस्थं वेश्मचान्यत् सुनिर्मितं बहुनिर्व्यूहसङ्कीर्णं तदर्श पवनात्मजः ब्राह्मणो अर्थे कृतं दिव्यं दिवि यत् विश्वकर्मणा विमानं पुष्पकं नाम सर्वरत्नविभूषितं परेण तपसा लेभे यद्कुबेरः पितामहाद् कुबेरम् ओजसा जित्वा लेभे तत् राक्षसेश्वरः इहामृगसमायुक्तः कास्तस्वर हिरण्मयैः सुकृतेत् आचितं स्तम्भैः प्रदीप्तमिव च श्रिया मेरुमन्दलसङ्काशैः आलिगत्पिरिवाम्बरं गूढाकारैः शुभाकारैः सर्वदा समलङ्कृतं ज्वलनार्थप्रतीकाशं सुकृतं विश्वकर्मणा हेमसोपानसंयुक्तं चारुप्रबलवैवेदिकम् जालवादायनैर्युक्तं काञ्चनैः स्फाटिकैरपि इन्द्रनीलमहानील मणिप्रबलवेदिकं विक्रमेण विचित्रेण मणिभिश्च महाधनैः निस्तुलाभिश्च मुक्ताभिस्थलेनाभिराजितं चन्तनेन च रक्तेन दमनीयनिपेन च सुपुण्यगन्तिना युक्तम् आदित्यतरुणोपमं विमानं पुष्पकं दिव्यम् आरुरोह महाकविः तत्रस्त तदा गन्तं पाणवक्ष्यान् अन्नसम्भवं दिव्यं सम्मूर्च्छितं जिकृत् रूपवन्तं इवानिलं स गन्धस्थं महासत्वं बन्धुर्बन्धुम् इवोत्तमम् एहित्युवाचेद चेव तत्र यत्र स रावणः ततस्तां प्रस्थितशालां तदर्श महतीं शुभाम् रावणस्य मनग्गान्तां
शान्ताम् इव करस्त्रियं मणिशोभान विकृतां हेमजाल विराजितां स्फाटिकैरावृतदलां तान्तान्तरितरूपिकां मुक्तापश्च प्रबालश्च रूप्य चामीकरैरपि विभूषितां मणिस्तम्भैः सुबहस्तम्भभूषितां समिर्द्विजभिर् अत्युच्चैः समन्तात् विभूषदैः स्तम्भैः पक्षैरिवात्युच्चैः दिवं सम्प्रस्थिताम् इव महत्या उदयास्तीर्णां पृथिवी लक्षणाङ्गया पृथिवीम् इव विस्तीर्णां सराष्ट्रगृहमालिनीं नादिदां मत्तभिर्गैर् दिव्यगन्धादिवासितां परात्यस्तरुणोपेदां रक्षो अधिप निर्षेवितां त्वं राम अहुर्धूपेन विमलां हंसपाण्डरां चित्रां पुष्पोपहारेण कल्माषिम् इव सुप्रभां मनसंह्लादजननीं पर्णस्यापि प्रसादिनीं तां शोकनाशिनीं दिव्यां श्रियं जननीं इव इन्द्रियार्थैश्च पञ्चभिरुत्तमैः तर्पयामास मादेव तदा रावणपालिता स्वर्गोऽयं देवलोकोऽयम् इन्द्रस्येवं पुरी भवेत् सिद्धिर्वेयं परा हि स्यात् सिद्धिर्वेयं परा हि स्यादित्यम् अन्यद मारुतिः प्रत्यायद इवावस्यत् तदिवंस्तत्र पवञ्चनान् दूतानिव महार्दूतैर्देवनेन पराजितान् दीपानां च प्रकाशेन तेजसा रावणस्य च अर्चिभिर्भूषणानां च प्रदीप्तेव अप्यमन्यत तदोपस्यत् कुदासीनं नानावर्णाम्बरस्सृजं सहस्रं वरनारीणां नानावेशविभूषितं परिवृत्ते अर्धरात्रे तु पाणनिद्रावसङ्गतं क्रीडत्वभरतं रात्रौ प्रसुप्तं बलवत्तदा तत्प्रसुप्तं विरुचे निःशब्दान्तरभूषणं निःशब्दहंसभ्रमरं यदा पद्मवनं महत् तासां संवृतदन्तानि मीलिताक्षाणि मारुतिः अवस्थ्यत् पद्मकन्तीनि पतनानि सुयोषितां प्रबुद्धानीव पद्मानि दासां भूत्वा क्षमाक्षये सवाक्षये पुनः संवृतपत्राणि रात्राविव बभुस्तदा इमानि मुखपद्मानि नियतं मत्तषट्पदाः अम्बुजानीव पुपुल्लानि प्रार्थयन्ति पुनः पुनः इरिचामन्यतः श्रीमान् उपपद्या महाकविः मेनेः गुणदस्तानि समानि सलिलोद्भवैः साधस्य शुशुभेशाला ताभिस्त्रीभिर्विराजिता शारदीव प्रसन्ना द्यौस्ताराभिरविशोभिता स च दाभिपरिव्रतः शुशुभे राक्षसाधिपः यदा ह्युडुपतिः श्रीमान् ताराभिरविसंवृतः याश्च्यवन्ते अम्बरातारा पुण्यशेषसमावृतः इमास्ता सङ्गदा कृत्स्ना इति मेने हरिस्तदा ताराणामिव सुव्यक्तं महदीनां सुभाषिषां प्रभावर्णप्रसादाश्च विरेजस्तत्र योषितां व्यावृत्तकचबीनस्रक् प्रगिन्नवरभूषणाः बाणं जयाम अकालेषु निद्रावहृतचेतसः व्यावृत्ततिलका काश्चित् उद्भ्रान्तनोपराः पार्श्वे कलितहाराश्च काश्चित् परमयोषितः मुक्ताहारवृताश्चान्यः काश्चित् विश्रस्तवाससः या वित्तरसनाधामाः किशोर्य इव वाहिदाः अकुण्डलतराश्चान्याः विच्छिन्न मृदिदस्रजः गजेन्द्रमृदिदा पुल्ला तथा इव महावने चन्द्रांसि गिरणाभाश्च हासांश्चित्कडाः हंसा इव बभुसुप्ताः स्तनमत्येषु योषिताम् अपरासं च वैदुर्या कादम्बा इव पक्षिणः हेमसूत्राणि चान्यासां चक्रवाक इवाभवन् हंसकारण्डवागिर्ना चक्रवागोपशोभिताः आपका इव दारेजुः जगनिः पुलिनैर्दिव किङ्गिनी जालसङ्गासास्ता हेम विपुलाम्बुजाः
भावग्राह यशस्तीराः सुप्तानत्तीवा बभुः मृदुष्वङ्गेषु कासांश्चित् कुचाग्रेषु च संस्थिताः अभुवुर्भूषणानीव शुभाभूषणराजयः अंशकान्तश्च कासांश्चिन् मुखभारुदकम्बिदाः उपर्युपरि वक्त्राणां व्याधूयन्ते पुनः पुनः दापदाः युवत्तूदाः पत्नीनां रुचिरप्रवाः नानावर्णा सुवर्णानां वक्त्रमूलेषु रेजिरे कवल्गुश्चात्रवासांश्चित् गुण्डलानि सुभाक्षिषां मुखमारुतसंवर्गात् मन्तं मन्तं सुयोषितां सर्गरासवगन्तैश्च प्रकृत्या सुरभिसुखः तासां वदननिःश्वास शिशवे रावणं तदा रावणान् नसङ्गाश्च काश्चित् रावणयोषितः मुखानि स्पशपत्नीनाम् उपजिक्रन् पुनः पुनः अत्यन्तं सक्तमनसो रावणे वरस्त्रियः अस्पदं सपत्नीनां प्रियं येव चरंस्तदा बाहुनूपनिधायां पारिहार्य विभूषितान् अंशुगानि च रम्याणि रमदास्तत्र शिष्यते अन्या वक्षसि चान्यास्त्या काश्चित् पुनर्भुजम् अवरात्वङ्गम् अन्यस्यास्तास्याश्चापरा भुजौ उरुपास्प खडीपृष्ठम् अन्योन्यस्य समाश्रिताः परस्परनिविष्टाङ्ग्यो मदस्तेहवशानुगः अन्योन्यस्य अङ्गसंस्पर्शात् प्रीयमाणा सुमत्यमाः एकीकृतभुजा सर्वः सुषुभस्तत्र योषितः अन्योन्यभुजसूत्रेण स्त्रीमाला कृता हि सा मालेव करितासूत्रे शुशुभे मत्तषट्पदा ददानां माधवे मासि उल्लानां वायुसेवनात् अन्योन्यमाला कृतितं संसक्तकुसुमोच्चर्यं व्यतिवेष्टितं सुस्कन्दम् अन्योन्यक्रमराकुलम् आसीत् वनमिवोत्तूदं स्त्रीवनं रावणस्य तत् उचितेष्वपि सुव्यक्तं न दासां योषितां तदा विवेकसख्यजादादं भूषणाङ्गां वरस्सजां रावणे सुखसंविष्टे दास्त्रियो विविधप्रभाः ज्वलन्तकाञ्चनादीपः प्रेक्षन्तानिमिषा इव राजर्षिपितृदैत्यानां गन्धर्वाणां च योषितः राक्षसानां च या कान्यास्तस्य कामवशं गताः युक्तकामेन दा सर्वा रावणेन हृदा स्त्रियः समदा मदनेनैव मोहिता काश्चिदागताः न तत्र काश्चित् प्रमदा प्रसह्य वीर्योपपन्नेन गुणेन लप्ताः न चान्यकामावि न चान्यपूर्वा विना वरार्हां जनकात्मजां तां न चाकुलीना न च हीनरूपा न दक्षिणा नानुपचारयुक्ता भार्याभवत्तस्य न हीनसत्त्वा न चाभिकान्तस्य न कामनीया बभूव बुद्धिस्तु हरिस्मरस्य यदि तृषि राघवधर्मपत्नी इमा यदा राक्षस राजभार्यः सुजातमस्येधि साधुबुद्धिः पुनश्च सो अचिन्तयत् आत्मरूपो ध्रुवं विशिष्टा गुणदो हि सीता पदायमस्यां कृतवान् महात्मा लङ्केश्वरकष्टमनाद्यकर्म इत्याशि श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे संकुलान्तपुरं नाम नवम सर्गः। श्री हरे नमः श्री हरे नमः जानिकान्तस्मरणं जय जय राम राम। पत्तावद् सर्गं दशमसर्गः मन्दोदरी दर्शनं तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितम् अपेक्षमाणो हनुमान् तदर्श शयनासनं कान्तकाञ्चन चित्राङ्गैर् वैदूर्यश्च वरासनैः महाकस्तरणोपेतैर्वर्णं महादनैः तस्य चैगतमे देशे सो अक्र्यमाला विभूषितं तदर्श पाण्डरं छत्रं ताराधिपतिसन्निभं जातरूपपरिक्षिप्तं चित्रभानु समप्रभम् अशोकमाला विदधं तदर्श परमासनं बालब्धहस्ताभिर्विद्यमानं समन्ततः कन्देश्च विविधैर्जुष्टं वरदूपेन दूपितं परमस्तरणास्तीर्णम् आविगाजिनं संवृतं कामभिर्वरमाल्यानां समन्तादुपशोभितं तस्मिन् जीमूलसङ्गासं प्रदीप्तोत्तमकुण्डलं लोहिताक्षमहाबाहुं महारजतवाससं
लोहितेनानुलिप्ताङ्गं शन्तनेन सुगन्धिना सन्ध्यारक्तमिवाकाशे दोयदं सदडित्कणम् प्रथमाभरणे दिव्यैः स्वरूपं कामरूपिणं सवृक्षपणकुल्माट्यं प्रसुप्तमिव मन्तरं क्रीडित्वा वरदं रात्रौ वराभरणभूषितं प्रियं राक्षसानां सुगावहम् एत्वाप्युपरदं चिञ्चापि तदर्शत्स महाकविः भास्करे शयने वीरं प्रसुप्तं राक्षसादिवं स्वसन्तं यदा नागं रावणं वानरश्रवः आसाद्य परमोद्विग्नः स्व अवासर्वन् सर्वत्र सुविधवत् अदारोहणम् आसाद्य वेदिकान्तरमाश्रितः शिवं राक्षससाद्दूलं प्रेक्ष्यते स्म महाकविः सुशिवे राक्षसीं दस्य स्वपद शयनोत्तमम् अन्धहस्तिनी संविष्टे यदा प्रश्रवणं महत् काञ्चनाङ्कदत्तौ च तदर्शत्स महात्मनः प्रेक्षित राक्षसेन्द्रस्य भुजाइन्द्रध्वजोपमौ ऐरावद विषाणाक्रैर्आबीडन कृतप्रणौ वज्रोल्लिखित पीणांसौ कृष्णचक्रपरीक्षतौ पीणौ सुजातांसौ सङ्गतौ बलसंयुतौ सुलक्षण नहाङ्गुष्टौ अङ्गुलीय कलक्षितौ संहतौ परिघाकारो हृदौ करिकरोपमौ विक्षिप्त शयने शुक्रैः पञ्चशीर्षा विवोरकौ सशक्षत च कल्पेन सुचितेन सुगन्धिना चन्तनेन परात्येन स्वनुलिप्तौ स्वलं कृतौ उत्तरस्त्रीं विमृदितौ गन्धोत्तमनिषेवितौ यक्षपण्डव गन्धर्व देवदानवराविनौ तदर्शत्स कविस्तस्य बाहुशयनसंस्थितौ मन्दरस्यान्तरे सुप्तौ महाहि ऋषिराविव ताभ्यां स परिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः ऋषिभे अचलसङ्गासः शृङ्गाभ्यां एव च मन्त्रः चोदपुण्णाकसुरभिर्बहुलोत्तमसंयुतः मृष्टा अन्नरससंयुक्तः बाणखण्डपुरत्सरः तस्य राक्षससिंहस्य निश्चक्राम महामुखात् शयानस्य विनिश्वास पूरयन्निव तत्गृहं मुक्तामणिविचित्रेण काञ्चनेन विराजितं मुकुटेन अपवृत्तेन कुण्डलोज्ज्वलिताननं रक्तचन्दनदिक्तेन तदाहारेण शोभिना पीनायत विशालेन रक्षसा अभिविराजितं पाण्डरेण अपवित्तेन सौम्येन सदजीक्षणं महार्घेण सुसंवीतं पीदेनोत्तम वाससा माषाराशि प्रदीकाशं निष्पसन्तं भुजङ्गवत् गाङ्गे महदिदोयान्ते प्रसुप्तमिव कुञ्जरं चतुर्भिः काञ्चने दीपे दीप्यमान चतुर्दशं प्रकाशीकृत सर्वाङ्गं मेघं विद्युद्गणैरिव पादमूलगतश्चान्य तदर्शसु महात्मनः पत्नी स प्रियवार्यस्य तस्य रक्षपतिर्गृहे शशिप्रकाशवदनाश्चारुकुण्डलभूषितः अम्लानमाल्याभरणः तदर्श हरियोदभः दत्तवादित्रकुशला राक्षसेन्द्रभुजाङ्गकाः पराभरणदारिण्यो निषण्ण तत्रुषे हरिः वज्रवैदुर्यगर्भाणि श्रवणान्ते शिघोषितां तदर्श दावनीयानि कुण्डलान्यङ्गदानि च तासां चन्द्रोपमैर्वक्त्रैः शुभैर्ललितकुण्डलैः वरराजविमानं तन्नवस्तारागणैरिव मदव्यायम् अखिन्नास्ता राक्षसेन्द्रस्तु योषितः देषु देषु अवकाशेषु प्रसुप्तास्तनुमत्यमाः अङ्गहारैस्तदैवान्यः कोमलैर्नृत्यशालिनी विन्यस्तशुभसर्वाङ्गी प्रसुप्तावरवर्णिनी काचिद्वी नाम परिष्वज्य प्रसुप्ता सम्प्रकाशते महानदी प्रकीर्णेन नलिनी पीडमाश्रिता अन्या कक्षगदेनैव मट्टुकेन असिदेक्षणा प्रसुप्ता वामिनी बाधि बालपुत्रेव वत्सला पडहं चारु सर्वाङ्गी पीड्यसेदे सुभस्तनी चिरस्य समनं लब्ध्वा परिष्वज्येव वामिनी काचित् पंसं परिष्वज्य सुप्ता कमललोचना तः प्रियतमं गृह्य सकामेव च कामिनी विवञ्चिम परिगृह्यान्या नियदा नृत्यशालिनी
निद्रावसम् अनुप्राप्ता सहकान्ते भामिनी अन्य कनकसङ्गासे मृदुपीनैर्मनोरमैः मृदङ्गं परिपीट्याङ्गैः प्रसुप्तमत्तलोचना भुजपास्पन्दरस्तेन कक्षगेन कुशोदरी पणवेन सहानित्या सुप्ता मदकृतश्रमा डिण्डिमं परिगृह्यान्या तदैवासक्त डिण्डिमा प्रसुप्ता तरुणं वत्सम् उपगुह्येव भामिनी काचिदाडम्बरं नारी भुजसंयोगपीडितं तत्त्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता कलसीम् अवविद्यान्या प्रसुप्ता वादिभामिनी वसन्ते पुष्पशबला मालेव परिमार्जिता पाणित्यं च कुचौ काचित् सुवर्णकलशोभमौ उपगुह्याबला सुप्ता निद्राबलपराजिता अन्या कमलपत्राक्षी पूर्णेन्दुसदृशानना अन्याम् आलिङ्ग्य शुश्रोणीं प्रसुप्ता मदविह्वला आदोद्यानि विचित्राणि परिष्वज्यापरा स्त्रियः निवेद्य च कुचै सुप्तः कामिन्य कामुकानिव दासाम् एकान्तविन्यस्ते शयानां शयने शुभे तदर्श रूपसम्पन्नाम् अवरांस कवि स्त्रियं मुक्तामणि समायुक्तैर्भूषणैः सुविभूषितां विभूषयन्तीम् इव तद् स्वश्रिया भवनोत्तमम् गौरीं कनकवर्णाङ्गीम् इष्टामन्तपुरेश्वरीं कविमन्दोदरीं तत्र शयानां चारुरूपिणीं सदां दृष्ट्वा महाबाहोर्भूषिता मारुतात्मजः तर्कयामास सीदेति रूपयौवनसम्पदा अश्वेन महदा युक्तो ननन्तहरियूदभः आस्फोटयामास चुचुम्बपुच्छं ननन्तचिक्रीडजहौ जहाम आस्फोटयामास चुचुम्बपुच्छं ननन्तचिक्रीडजहौ जहाम स्तम्भान् निपपादभूमौ निदर्शयन् स्वां प्रकृतिं कवीनाम् आस्फोटयामास चुचुम्बपुच्छं ननन्तचिक्रीडजहौ जगाम स्तम्भान् आरोहन् निपपादभूमौ निदर्शयन् स्वां प्रकृतिं कवीनाम् इत्यस्य श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्दशसहस्रयां संहितायां सुन्दरकाण्डे मन्दोदरी दर्शनं नाम दशमः सर्गः। श्री हरे नमः श्री हरे नमः श्री हरे नमः जानिकान्तस्मरणं जय जय राम राम। மந்தோதரி தரிசனம் சீதன் நினச்சி மந்தோதரி தரிசனம் பண்ணுறாரு. சீதன் நினச்சி ஒரே சந்தோஷப்படுறாரு. 11வது सर्गम् एकादश सर्गः बाणभूमि विषयः अवधूय चदां बुद्धिं बभुवावस्थितस्तदा जगाम चापरां चिन्तां सीतां प्रति महाकविः न रामेण वियुक्ता सा स्वप्तमर्हति भामिनी न भोक्तुं नाप्यलङ्कर्तुं न बाणम्बुभे सेवितं नान्यं नरमुपस्तादुं सुराणामपि नेश्चस्वरं न हि रामसमः कश्चित् विद्यते त्रिदशेष्वपि अन्येयं गिरि निश्चित्य बाणमूमौ शराजचारसः क्रीडिते नापराक्लान्ता ईदेन च तदापरा तत्तेन चापराक्लान्तः बाणविप्र हतास्पतदा मरजेषु मृदङ्केषु पीडिकासु च संस्थिताः मुख्येषु संविष्टश्चापरा स्त्रियः अङ्गनानां सहस्रेण भूषितेन विभूषणैः रूपसंलापशीलेन युक्ता गीतार्थभाषिणा देशकालाभियुक्तेन युक्तवाक्याभिधायिना तदापि तदसंसुप्तं तदर्श हरियूदभः अन्यत्रापि परस्त्रीणां रूपसंलापशालिनां सहस्रं युवतीनां तु प्रसुप्तं स तदर्शः देशकालाभियुक्तं तु युक्तवाक्याभिधायि च तासां मध्ये महाबाहुः सुषुभे राक्षसेश्वरः गोष्ठे महति मुख्याणां तवां मध्ये यदा वृषः स राक्षसेन्द्र सुषुभेदापि परिव्रत स्वयं हरेणुभिर्यदारण्ये परिहीर्णो महत्विभः सर्वकामैर्विभेदं च बाणभूमि महात्मनः तदर्श कविधादूलस्तस्य रक्षपदेर्गृहे मृगाणां महिषाणां च वराहाणां च भागशः तत्र न्यस्तानि मांसानि बाणभूमौ तदर्शसः लोक्मेषु च विशालेषु वाजिनेषु आर्तपक्षिदान् तदर्श कविसादूलो मयूरान् कुक्कुडांस्तदा वराहवाक्रीन सकान् तदिसवचलायुधान् सल्यानमृगमयूरांश्च हनुमान् अन्ववेक्षत प्रकरान् विविधान् सिद्धान् चकरोणत्पक्षितान् महिषान् एकशल्यांश्च चाकांश्च कृतनिष्ठितान्
लेख्यान् उच्चावचान् पेयान् भोज्यानि विविधानि च तदां तदाम्ल तदाम्ल लवण तदाम्ल लवणोत्तम सहित विविधै विविधै रागषाढवैः आरुणोपरकेयूरिर् अपवित्तिर्महाधनैः बाणभाजन विक्षिप्तैः बलैश्च विविधैरपि कृतपुष्पोपहार भूरधिकं पुष्यति श्रियं तत्र च विन्यस्तैः सुश्लिष्टैः शयनासनैः बाणभूमिर्विदाभिवह्मीं वह्नीं प्रदीप्ते वे वोपलक्ष्यते बहुप्राकारे विविधे परसंस्कारसंस्कृतैः मांसैः कुशलसंयुक्तैः बाणभूमिगति पृथक् दिव्या प्रसन्ना विविधा सुरा तदुसुरा अभि सर्गरासवमत्वात्विक पुष्पासवबलासवः वासचूर्णश्च विविधे पृष्ठस्तस्तैः तैस्तैः पृथक् पृथक् सन्ददा शुशिवे भूमिर्माल्यश्च बहुसंस्थितैः हिरण्मयश्च विविधैर्भाजनैः स्फाटिकैरपि जाम्बूनतमयश्चान्यैः करैरभिसम्वृता राजदेषु च कुम्भेषु जाम्बूनतमयेषु च बाणश्रेष्ठं च तदा भूरि कविस्तत्र तदस्य सह स्व अवश्य चादुकुम्भवनि श्रीयोर्मणिमयानि च राजधानि च पूर्णानि भाजनानि महाकवि क्वचिद् अर्थावशेषानि क्वचिद्भीतानि सर्वशः क्वचिन्नैव प्रभीतानि पाणानि च तदर्शः क्वचित् भक्ष्यांश्च विविधान् क्वचित् पाणानि भागशः क्वचित् अन्नावशेषानि पश्चन्यैव चचारः क्वचित् प्रभिन्नैः करगैः क्वचिदालोलितैर्कड़ैः क्वचित् संरक्तमाल्यानि मूलानि च फलानि च शयनान्यत्र नारीणां सुप्राणि बहुधा पुनः परस्परं समाश्लिष्य काश्चित् सुप्ता वराङ्गनाः काश्चिश्च वस्त्रमन्यस्याः स्वपत्न्या परिधाय च आहृत्य चाबला सुप्ता निद्राबलपराजितः तासाम् उत्स्वासवादेन वस्त्रं माल्यं च गात्रजं नात्यर्थं स्पन्दते चित्रं प्राप्य मन्दविवानिलं चन्दनस्य च क्षीरस्य सीदोर्मधुरसस्य च विविधस्य च माल्यस्य धूपस्य विविधस्य च बहुधा मार्गस्तत्र गन्धविविधमुद्वहन् रसानां चन्दनानां च धूपानां चैव मूर्छितः प्रभवो सुरभिर्गन्तौ विमाने पुष्पके तदा श्यामावदादस्तान्त्रान्य काश्चित् कृष्णावराङ्गनाः काश्चित् काञ्चनवर्णाङ्क्य प्रमदा राक्षसालये तासां निद्रावसत्पाश्च मदनेन च मूर्छितं पद्मिनीनां प्रसुप्तानां रूपमासीत्यदैव हि एवं सर्वम् अशेषेण रावणान्तपुरं कविः तदर्शसु महातेज न तदर्शश्च जानकीं निरीक्षमाणश्च तदा दास्त्रियः स महाकविः जगाम महतीं चिन्तां धर्मसात्वसंगितः परदार अवरोधस्य प्रसुप्तस्य निरीक्षणम् इदं खलु ममात्यर्थं धर्मलोपं करिष्यति न हि मे परदाराणां दृष्टिर्विषयवर्तिनि अयं छात्र मया दृष्टः परदारपरिग्रहः अस्य प्रादुरभूच्चिन्ता पुनरन्या मनस्विनः निश्चितैकान्तचित्तस्य कार्यनिश्चयदर्शिनी कामुं दृष्टा मया सर्वा निष्पस्ता रावणस्त्रयः न हि मे मनसः किञ्चित् वैकृत्यमुपपद्यते मनोहियेतु सर्वेषाम् इन्द्रियाणां प्रवर्तने शुभ अशुभ अवस्थासु कश्च मे सुख्यवस्थितं नान्यत्र च मया शक्या वैदेहि परिमार्गितुं स्त्रियो हि स्त्रीषु दृश्यन्ते सर्वदा परिमार्गणे यस्य सत्त्वस्य या योनिः तस्यां तत् परिमृक्यते न शक्या प्रमदा नष्टा मृगेषु परिमार्गितं तदिदं मार्गितं तावत् चित्तेन मनसा स्मया रावणन्दपुरं सर्वं दृश्यते न च जानकी देवगन्धर्वकन्याश्च नागकन्याश्च विद्यमान् अपेक्षमाणो हनुमान् नैवापश्यत् जानकीं तामवश्यन् कविस्तत्र पश्यंश्चान्या वरस्त्रियः अवक्रम्य तदा वीरः तत्यादुमुपचक्रमे स भूयस्तु परं श्रीमान् मारुतिर्यत्नमास्थितः आबाणभूमिमुत्सृज्य दां विचेतुं प्रचक्रमे इत्याश्री श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकां संहितायां सुन्दरकाण्डे बाणभूमि विचयो नाम 11 सर्गः 12வது सर्गं 12 सर्गः हनुमत् विषादः
ततस्य मध्ये भवनस्य मारुतिर्ददागृहश्चित्रगृहा निशागृहान् जगाम सीतां प्रतिदर्शनोत्सुको अचैव तां पश्यति चारुदर्शनां स चिन्तयामास ततो महाकविः प्रियाम् अवश्य रघुनन्दनस्यतां ध्रुवं न सीता क्रियते यदा न मे विचिन्वदो दर्शनमेधि मैथिली सा राक्षसानां प्रवरेण जानकी स्वशील संरक्षत तत्परा सती अनेन नूनं परितुष्टकर्मणा अदा भवेदाद्यपदे वदे स्थिता विरूपरूपा विकृता विवर्चसो महाननातीर्कविरूपदर्शनाः समीक्ष्य सा राक्षस राजयोषितो वयात्मिनष्टा जनकेश्वरात्मजा श्रीरामदृष्ट्वा क्षणवाप्य पौरुषं विकृत्य कालं वानरिश्चिरं न मे अस्ति सुग्रीव समीपकागरिः सुतीक्ष्णदन्तो परमंशवानरः दृष्टवन्तपुरं सर्वं दृष्टा रावणयोषितः न सीता दृश्यते सात्वे वृथा जातो मम श्रमः किं न मां वानराः सर्वे कथं वक्ष्यन्ति सङ्गताः अत्वा तत्र त्वया वीर किं कृतं तत्पतस्पुनः अदृष्ट्वा किं प्रवक्ष्यामि तामहं जनकात्मजां त्वं तायम् उपैष्यन्ति कालस्य व्यतिवर्तते किं वा वक्ष्यति वरदत्तश्च जाम्बवानङ्गतस्य सह कथं पारं समुद्रस्य वानराश्च समागतः अनिर्वेदश्रियामूलम् अनिर्वेद परं सुखम् अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः करोति सबलं जन्तु कर्म यत्तत् करोति सः तस्मात् अनिर्वेदकरं यत्नं चेष्टे अहमुत्तमं वो यस्तावत् विशेष्यामि न यत्र विषयकृतः अदृष्टां च विशेष्यामि देशान् रावणपालितान् आबाणशाला विचितास्तदा पुष्पगृहाणि च चित्रशालाश्च विचिताः भूयक्रीडागृहाणि च विस्फुटान्तरत्याश्च विमानानि च सर्वशः इति सच्चिन्त्य भूयो अभि विचेदमुपचक्रमे भूमिगृहां चैत्यगृहान् गृहादिगृहकाणपि उत्पतन् निष्पतंश्चापि दृष्टन् गच्छन् पुनः पुनः अवावृण्वश्च द्वाराणि कवाडानि अवगाडयन् प्रविशन् निष्पतंश्चापि प्रवदन् उत्पतन्नपि सर्वम् अत्यवकाशं च विचचारमहाकविः चतुरङ्गकुलमात्रो अपि नावकाशस्य विद्यते रावणन्दपुरे तस्मिन् यं कविर्न जगामसः राहारान्तरोत्याश्च वेदिकाश्चैत्य संश्रयाः तीर्किका पुष्करिण्यश्च सर्वेदेनावलोकितं राक्षस्य विविधाकार विरूपा विकृतास्तदा दृष्टा हनुमता तत्र न तु सा जनकात्मजा रूपेण अप्रतिमा लोके वरा विद्याधरस्त्रियः दृष्टा हनुमता तत्र न तु राघवनन्दिनी नागकन्या वरारोहाः पूर्णचन्द्रनिवारणः दृष्टा हनुमता तत्र न तु सीता सुमध्यमा प्रमथ्य राक्षसेन्द्रेण नागकन्या बलात्कृताः दृष्टा हनुमता तत्र न सा जनगणन्तिनी विशो अवश्यंस्ता महाबाहुः अस्यंश्चान्या वरस्त्रियः विषसादमुहुद्दीमान् हनुमान् मारदात्मजः उद्योगं वानरेन्द्राणां प्लवनं सागरस्य च व्यर्थं वीक्ष्य अनिल सुदश्चिन्तां पुनरुपागमत् अवतीर्य विमानाश्च हनुमान् मारदात्मजः चिन्तामुपजहामाद शोकोपहतचेतनः इत्याश्य श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रायां संहितायां सुन्दरकाण्डे हनुमत् विषादो नाम द्वादशसर्गः 13వ सर्गं पारायणं त्रयोदशो सर्गः हनुमन् निर्वेदः विमानात् संक्रम्य प्रागारं हरिपुङ्गवः हनुमान् वेगवान् आसीत् यदा विद्युद्गणान्तरे सम्परिक्रम्य हनुमान् रावणस्य निवेशनम् अदृष्ट्वा जानकीं सीताम् अब्रवीत् वचनं कविः भूयिष्ठुं लोलितालङ्गा रामस्य चरदा प्रियं न हि पश्यामि वैदेहीं सीतां सर्वाङ्गशोभनां पल्वलानि तडागानि सरांसि सरितस्तदा तथ्यो अनुभवनान्ताश्च दुर्गांश्च धरणीधराः लोलिता वसुधा सर्वा न तु पश्यामि जानकीम् इह सम्पादिना सीता रावणस्य निवेशने आख्याता कृत्रराजेन न च पश्यामि तामहं किं न सीता द वैदेही मैथिली जनकात्मजा उपदिष्टेद विवशा रावणेन हृदा बलात् क्षित्रम् उत्पततोन्वन्ये सीतामादाय रक्षसः दिव्यतो रामम् अबाणानां
अंतरा पतिता भवेत् अथवा ह्रियमाणाय पदि सिद्धनिषेविते मन्ये पतितमाद्याय हृदयं प्रेक्ष्य सागरं रावणस्य गुरुवेगेन भुजाब्जं पीडितेन च तदा मन्ये विशालाक्ष्या त्यक्तं जीवितमर्यमार्यया अवर्यपरिवाणूनं सागरं क्रमुदस्तदा यचेष्टमाणा पतिता समुद्रे जनकात्मजा आहो क्षुत्रेण चाणेन रक्षन्ति शीलमात्मनः अवन्तुर्भक्षिता सीता रावणेन तपस्विनी अथवा राक्षसेन्द्रस्य पत्नीभिर् असितेक्षणा अदुष्टा दुष्टभावाभिर्भक्षिता स भविष्यति सम्पूर्णचन्द्रप्रतिमं पद्मपत्रनिपेक्षणं रामस्य ध्यायति वक्त्रं पञ्चत्वं कृपणा गदा हा राम लक्ष्मण इत्येवं हा अयोध्ये चेति मैथिली विलभ्य बहु वैदेही न्यस्तदेहा भविष्यति अथवा निहिता मन्ये रावणस्य निवेशने नूनं लालप्यते सीता पञ्चरस्तेव सारिका जनकस्य सुधा सीता रामपत्युसुमध्यमा कथमुत्पलवक्त्राक्षी रावणस्य वशं व्रजेत् विनष्टा वा प्रनष्टा वा तदा वा जनकात्मजा रामस्य प्रियभार्यस्य न निर्वेदयितुं श्रमं निवेद्यमाने दोषः स्यात् दोषः स्यात् अनिवेदनः कथं नु खलु कर्तव्यं विषमं प्रतिपादि मे अस्मिन्नेवं गदे कार्ये प्राप्तकालं समं च किं भवेदिति पदं भूयो हनुमान् प्रविचारयन् यदि सीताम् अदृष्पाहं वानरेन्द्रपुरीं विबद्ध गमिष्यामि ततः को मे पुरुषार्थो भविष्यति ममेदं लङ्कनं व्यर्थं सागरस्य भविष्यति प्रवेशश्चैव लङ्काय राक्षसानां च दर्शनं किं मां वक्ष्यति सुग्रीवो हरयो वा समागताः किष्किन्धां समनुप्राप्तं दौवा दशरथात्मजो गत्वा तु यदि काकुत्स्थं वक्ष्यामि परमप्रियं न दृष्टेति मया सीता ततस्त्यक्षति जीवितं परुषं दारुणं क्रूरं तीक्ष्णमिन्द्रियदावनं सीतानिमित्तं दुर्भाग्यं श्रुत्वा स न भविष्यति तं तु कृच्च कथं दृष्ट्वा मानसं तुसानुरक्तो मेधावी न भविष्यति लक्ष्मणः विनष्टो प्रातरौ श्रुत्वा वरदो अभिपमरिष्यति वरदं च मृतं दृष्ट्वा शत्रुघ्नो न भविष्यति पुत्रान् मृतं समीक्ष्याद न भविष्यन्ति मातरः कौसल्या च सुमित्रा च कैकेयी च न संशयः तदच्च सत्यसन्धश्च सुग्रीवप्लवकादिवः रामं तथागतं दृष्ट्वा ततस्त्यक्षति जीवितं दुर्मणा व्यदिता दीना निराणं ततवस्विनी पीडिता भर्तृशोकेन त्वमा त्यक्षति जीवितं वालिजेन तु दुःखेन पीडिता शोककर्षिता पञ्चत्वं च गदे राज्ञे दारावि न भविष्यति माता पित्रो विनाशेन सुग्रीवव्यसनेन च कुमाराप्यङ्गतः कस्मात् धारयिष्यति जीवितं भद्रजेन तु दुःखेन ह्यभिभूता वनौकसः शिरांसि अभिहनिष्यन्ति तलेर्मुष्टिभिर्येव च शान्तेन अणुप्रधानेन बाणेन च यशस्विना लालिता कविराजेन प्राणं त्यक्षन्ति वानरः न वनेषु न शैलेषु न निरोधेषु वा पुनः क्रीडाम् अनुभविष्यन्ति समेत्य कविकुञ्जरः सपुत्रधारा सामात्य भर्तृव्यसनपीडिताः शैलाक्रेभ्यः पदिष्यन्ति समेत्य विषमेषु च विषमुद्बन्धनं वापि प्रवेशं ज्वलनस्य वा उपवासमदोसक्त्रं शस्त्रं प्रचलिष्यन्ति वानरः घोरमारोदनं मन्ये तदेमयि भविष्यति इक्ष्वाकुकुलनाशश्चैव वनौकसां स्वाहं तैव गमिष्यामि किष्किन्धां नगरीं विदः न च शक्ष्याम्यहं द्रष्टुं सुग्रीवं मैथिलीं विना मत्यगच्छति चेहस्ते धर्मात्मानो महारथौ आशयादौ हरिष्येदे वानराश्च मनस्विनः हस्तादानो मुहादानो नियतो वृक्षमूलिकः वानप्रस्थो भविष्यामि न दृष्ट्वा जनकात्मजां सागरान्नूपजे देशे बहुमूलबलोदके चित्तां कृत्वा प्रवेक्ष्यामि समित्तमरणे सुतम् उपविष्टस्य वा सम्यक् लिङ्गिनं साधयिष्यतः शरीरं वक्षयिष्यन्ति वायसा स्वापदानि च इदं महर्षिभिर्दृष्टं निर्ज्ञानं विधि मे मदिः
सम्यगाव प्रवेक्ष्यामि न चेत् पश्यामि जानकीं सुजातमूला सुभगा कीर्तिमाला यशस्विनी प्रवक्ता चित्ररात्राय मम सीता अपश्यतः तापसो वा भविष्यामि नियतो वृक्षमूलिकः नेदप्रतिगमिष्यामि ताम् अतुष्पा असुदेक्षणां यदि प्रतिगच्छामि सीतामनधिगम्यताम् अङ्गदसहदैः सर्वैः वानरैर्न भविष्यति विनाशे बहवो दोष जीवन्वत्राणि पश्यति तस्मात् प्राणां धरिष्यामि ध्रुवो जीवति सङ्गमः एवं बहुविधं दुःखं मनसा धारयन्मुहुः नात्यगच्छत् तदा पारं शोकस्य कविकुञ्जरः तदा विक्रमम् आसाद्य धैर्यवान् कविकुञ्जरः रावणं वा वदिष्यामि दशग्रीव महाबलम् आमस्तु हृदा सीता प्रत्याचीर्णं भविष्यति अदवैनं समुक्षिप्य उपद्युपरिवसागरं रामायो उपहरिष्यामि पशुपदेरिव इति चिन्तां समापन्नः सीताम् अनधिगम्यतां ज्ञानशोकपरेदात्मा चिन्तयामास वानरः यावत् सीतां हि पश्यामि रामपत्नीं यशस्विनीं तावदेतां पुरीं लङ्कां विचिनोमि पुनः पुनः संवादिवचनाच्चापि रामं यत् ध्यानयाम्यहम् अवश्यं राघवो बाल्यां निर्दह्यत् सर्ववानरान् इहैव नियदाहारो वत्स्यामि नियतेन्द्रियः न मत्कृते विनश्येयुः सर्वे ते नरवानराः शोकवनिगा चेयं दृश्यते या महात्मा इमाम् अभिगमिष्यामि न हीयं विचिता मया असुनरुत्रां सदादित्यान् अश्विनौ मरुतो अविच नमस्कृत्वा गमिष्यामि रक्षसां शोकवर्तनः यत्पादु राक्षसान् धर्मान् इक्ष्वाकुकुलनन्दिनीं सम्प्रदास्यामि रामाय यदा सिद्धिं तपस्विने स मुहूर्तमिव त्यात्वा चिन्तावक्रदिदेन्द्रियः उदतिष्ठन् महातेज हनुमान् मारुतात्मजः नमोस्तु रामाय स लक्ष्मणाय देव्य च तस्यै जनकात्मजाय नमोस्तु रुद्रेन्द्र यमानिलेभ्यो नमोस्तु चन्द्रार्कमरुद्गणेभ्यः तदेभ्यस्तु नमस्कृतः सुग्रीवाय च मारुतिः दिशः सर्वः समालोक्य अशोकवनिकां प्रति स गत्वा मनसा पूर्वम् अशोकवनिकां शुभाम् उत्तरं चिन्तयामास वानरो मारुतात्मजः ध्रुवं तु रक्षो बहुल भविष्यति वनाकुला अशोकवनिका चिन्त्य सर्वसंस्कारसंस्कृता दक्षिणश्चात्र विहिता नूनं रक्षन्ति पादवान् भगवानपि सर्वात्मा नादिक्षोभं प्रवादिवै संक्षिप्तो अयं मयात्माच्च रामार्थे रावणस्य च सिद्धिं मे संविदास्यन्ति देवा शशिगणास्पृह ब्रह्मा स्वयंभुर्भगवान् देवाश्चैव दिशन्तु मे सिद्धिमग्नश्च वायुश्च पुरुहूतश्च वज्रपुत् वरुणपाशहस्तश्च सोमादित्यो तदैव च अस्मिनौ च महात्मानो मरुद सर्व एव च सिद्धिं सर्वाणि भूतानि भूतानं चैव यः प्रभुः दास्यन्ति मम ये चान्ये चतुष्टाः पदि गोचराः चतुष्टः पदि गोचराः तदुन्नसं पाण्डरतन्तमव्रणं शुचिस्मितं वत्तपलासलोचनं रक्षे तदाद्य वदनं कदान्वहं प्रसन्नधाराधिपतुल्यदर्शनं पुत्रेण पापेन नृशंसकर्मणा सुधारणालङ्कृतवेषधारिणा फलाभिभूता ह्यबला तपस्विनी कथं नु मे दृष्टिपदे अत्यसा भवेत् इत्याशि श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रकाव्ये संहितायां सुन्दरकाण्डे हनुमन् निर्वेदो नाम त्रयोदश सर्गः। श्री हरि नमः श्री हरि नमः श्री हरि नमः जानिकान्तस्मरणं जय जय राम राम सीतापते राम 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 14வது 14வது सर्गं चतुर्दश सर्गः अशोकवनिका विषयः समुहूर्तमिव ध्यात्वा मनसा चाधिकं यदाम् अवप्लुतो महातेजः प्राहारं तस्य वेष्मणः तदु संहृष्टसर्वाङ्गः प्राकारस्थो महाकविः पुष्पिताक्रान् वसन्तादौ अदर्श विविधान् प्रमान् सारान् अशोकान् भव्यांश्च चम्बकांश्च सुपुष्पितान् उत्तालकान् नागवृक्षांश्च च्यूतान् कविमुखानपि अदाम्रवणसञ्जन्नां तदा सतसमावृतां यामुक्त इव नाराश्चः पुप्लवे वृक्षवाटिकां
स प्रविश्य विचित्रां तां विहगैरभिनादितां राजतिः काञ्चनश्चैव पादभिः सर्वतोपृतां विहगैर्मृगसङ्गैश्च विचित्रां चित्रकाननाम् उदितादित्य संगासां ददर्श हनुमान कविः तदां नानाविधैर्वृक्षैः पुष्पोप कपलोपगैः कोकिलभृङ्गराजश्च मत्तनित्यं निषेवितां प्रसृष्टमणिजयकाले मृगपक्षिसमाकुले मत्तपर्हिनः सङ्गुष्टां नानात्मजकणायुधां मार्गमाणवरारोहां राजपुत्रीमणिन्तिदां सुखं प्रसुप्तान् विहगान् बोधयामास वानरः उत्कटद्विजगणैः पक्षैशाला समाहतः अनेकवर्णा विविधः मुमुचु पुष्पवृष्ट्यः पुष्पावकीर्णशुशुभे हनुमान् मारुतात्मजः अशोकवणिका मध्ये यदा पुष्पमयो गिरिः विषसर्वप्रदावन्तं वक्षसन्दगदं कविं पुष्पा सर्वाणि भूतानि वसन्तैव मेनिरे विक्षिप्य पतितिः पुष्पै अवकीर्णा कृतकृतैः अराज वसुधा तत्र प्रमदेव विभूषिता तरस्विनादे तरसा अविकम्पितः कुसुमानि विचित्राणि मुमुचुः कविना तथा विद्रुतपत्रशिखरः शीर्णपुष्पपलाक्रमः नक्षत्रवस्त्राभरणः दूर्धा इव पराजितः अणुमदा वेगवदा कम्पितास्ते रहोत्तमः पुष्पपर्णफलान्याशो मुमुचुः पुष्पशालिनः विहङ्गसङ्गहीनास्ते स्कन्दमात्राश्रयात्मः पपुवुरहमः सद्भिः मारुदेनेव विद्युतः यद्दुदकेषु युपतिर्यदा मृदितवर्णका निष्पीत सुपतन्तोष्टिः नखैर्तन्तश्च विक्षुता पदा लाङ्गूलहस्तश्च शरणाप्त्यां च वर्तिता अभुवा अशोकवणिका सबग्नवरपादवा महालदानां तामानिः यदमत्तरसा कविः यदा तादृशी विन्यस्यः मेघचालानि मारुतः स तत्रः मणिभूमिश्च अजतिश्च मनोरमः तदा काञ्चनभूमिश्च तदर्श विचरन् कविः पाविश्च विविधाकारः पूर्णः परमवारिणाः महाशिर्मणिशोभाने भववन्नस्ततस्ततः मुक्तप्रवालसिगदा स्फाटिकान्तरकुट्टिमाः काञ्चने कर्भिश्चित्रैः धीरचिरुपशोभिताः पुल्लपद्मलवनाश्चक्रवाकोपपूजिताः नत्युहृतसङ्गुष्टः हंससारसनादिताः दीर्घाभित्वमयुक्ताभिः हरिद्भिश्च समन्ततः अमृतोपमदोयाभिः शिलाभिरुपसंस्कृताः तदा सरिरवदताः सन्तानकुसुमावृताः नानाकुल्मावृतगणाः हरिवीरकृतान्तराः तदो अम्बुधरसङ्कासं प्रवृत्तशिखरं गिरिं विचित्रकूडं कूडश्च सर्वतः परिवारितं शिलागृहैरवदतं नानावक्षैः समावृतं अदर्श हरिसादूलो रम्यं जगतिपर्वतम् अदर्शच्च नहत्तस्पन् नदीं निभवति द्रुतां कविः अङ्गादिव समुत्पत्त्यः प्रियश्च पतितां प्रियां जले निवेदिताप्रास्त्यः पादभिरुपशोभितां आद्यमानां इव कृत्तां समतां प्रियबन्धुभिः पुनरावर्तदोजां च तदर्शच्च महाकविः प्रसन्नामिव कान्तस्य कान्तां पुनरुपस्थितां तस्यादूराश्च पत्न्योः नानात्मजकणायुधः अदर्श स हर्षादूलो हनुमान् मारुतात्मजः कृत्रिमां तिर्किकां चापि पूर्णां शीलेन वारिणां मणिप्रवरशोभानां मुक्तासिगतशोभितां विचित्रैर्मिघसङ्गैश्च विचित्रां चित्रकारणां तासादिः महद्भिश्च निर्मितैर्विश्वकर्मणा कृत्रिमैः कारणैश्चाभिः सर्वतः समलं कृताम् एके चित्तपादवस्तत्र बलोपकाः विचित्रसंवृतापक्षः प्रदीप्ता इव सर्वतः पुण्णाः शब्दपर्णाश्च चम्बकोत्तालकास्तदा तच्चक्रः सविदत्तिका सर्वे सौवर्णवैवेदिकः तदा प्रधाने बहिभिः पर्णश्च बहिर्कृतां काञ्चनीं संसवां येघां ददर्श हनुमान् कविः कृतां हेम मयि विस्तु वेदिकाभिः समन्ततः स्व अवस्यत् भूमिभागांश्च गर्तप्रश्रवणानि च सुवर्णकक्षान् अवरान् तदर्शः शिशिसन्निपान् तेषां कृमाणां प्रभया
मेरोरिव दिवाकरः अमन्यत तदा वीरः काञ्चनो अस्मीति बाणरः ता काञ्चने दरुणैर्मारुदेन च बीजितां किङ्किणी शतनिर्घोषां तृष्टः विस्मयमागमत् सपुष्पिताक्रां रुचिराम तरुणाङ्करं पल्लवां नामारुह्य महाबाहुः सिंसवां पर्णसम्प्रदां इदौ द्रक्ष्यामि वैदेहीं रामदर्शनलालसाम् इदश्चेतश्च दुःखार्तां सम्वदन्तीं यदृच्छया अशोकवणिगा चेयं क्रीडम्रम्य दुरात्मनः चम्बकश्चन्दनैश्चापि अखिलैश्च विभूषिता इयं च नलिनी रम्यः त्वजसङ्गनिषेविता इमां स राममहिषी त्वमेष्यति जानीहि सा राममहिषी राघवस्य प्रिया सति अणसञ्चारकुशला त्वमेष्यति जानीहि अथवा मृगसापाक्षी अणस्यास्य विचक्षणा अणमेष्यति साध्येः रामचिन्तानुकर्षिता रामशोकाभिसन्तप्ता सा देवी वामलोचना वनवासे सदा नित्यं येष्यते वनचारिणे वने चरणं सततं नूनं स्पृहयते पुरा रामस्य दयिता भाग्य जनकस्य सुता सति सन्ध्याकालम् अनाश्यामः त्वमेष्यति जानीहि नदीं क्षेमं शिवजलां सन्ध्यार्थे वरवर्णिनी तस्याश्चाप्य अनुरूपेयम् अशोकवणिका शुभाया पार्थिवेन्द्रस्य पत्तिरामस्य सम्पदा यदि जीवति सा देवी ताराधिप निवारणा आहमिष्यति सावस्त्यम् इमां शिवजलां नदीम् एवं तु मत्वा हनुमान् महात्मा प्रतीक्षमाणो मणिचन्द्रपत्नीम् अवेक्षमाणस्य तदर्श सर्वं सुपुष्पिते पत्रगणे निलीनः इत्यस्य श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रकाव्यं संहितायां सुन्दरकाण्डे अशोकवणिका विजयो नाम चतुर्दश सर्गः श्री हरे नमः श्री हरे नमः श्री हरे नमः जानीकान्तस्वामी जय जय राम राम 15வது சர்க்கம் சீதா தர்சனம் ரொம்ப விசேஷம் சீதா தர்சனம் பஞ்சதச சர்க்கः சீதோபலம்பः सवीक्षमाणस्तत्रस्थौ मार्गमाणश्च मैथिलीम् अवेक्षमाणश्च महीं सर्वां ताम् अन्ववीक्षत सन्तानकलताभिश्च पादभिरुपशोभितां दिव्यगन्धरसोपेदां सर्वदा समलङ्कृतां तां च नन्दनसङ्काशा मृगपक्षिभिरावृताम् अन्यप्रासादसम्पादां कोकिलाकुलनिष्पणां काञ्चनोत्पलपद्माभिर्वाभिभिरुपशोभितां भक्वासनं उदोपेदां बहुभूमिगृहायुधां सर्वत्र कुसुमैरम्या बलवद्भिश्च पादभिः पुष्पितानाम् अशोकानां श्रिया सूर्योदयप्रभां प्रदीप्तामिव तत्रस्थौ मारुति सुमसमुदैक्षत निष्पत्रशाखां वेगैः क्रियमाणां विवासकृते विनिष्पदद्भिः सदसश्चित्रैः पुष्पापदंसकैः अमूलपुष्पनिशितैः अशोकैः शोकनाशनैः पुष्पपारादिपारश्च प्रसद्दिव्यमेदिनीं कर्णिकारैः कुसुमितैः किंसुकैश्च सुपुष्पितैः सदेशप्रभया देशां तदीप्तैव सर्वतः पुन्नाकशब्दपर्णाश्च चम्पकात्तालकास्तदा विवृत्तमूला बहवः शोभन्ते स्म सुपुष्पिताः साधुकुम्भनिवा केचिदग्निशिखोपमाः नीलाञ्जनिवा केचित् तत्राशोकः सहस्रशः नन्दनं विविधोत्यानं यच्चित्रं चैत्ररथं यदा अधिवृत्तम् इवाचिन्त्यं दिव्यं रम्यं श्रियावृतं द्वितीयं इव चाभासं पुष्पज्योतिर्गणायुधं पुष्परत्नसदैश्चित्रं पञ्चमं सागरं यदा सर्वत्र पुष्पे निशितं पादभिर्मधुगन्धिभिः नानानिनादिर्उद्यानं रम्यमृगगणैर्प्रजैः अनेकगन्धप्रवहं पुण्यगन्धमनोरमं शैलेन्द्रमिव गन्धाढ्यं द्वितीयं गन्धमादनम् अशोकवणिकायां तु अस्यां वानरपुङ्गवः न तदर्शाविदूरस्थं चैत्यप्रासादमुच्छ्रितं मध्ये स्तम्भस्थले सहस्रेण स्थितं कैलासपाण्डरं सवालकृतसोपानं सप्तकाञ्चनवेदिकं पुष्टन्तमिव चक्षुंषि द्योतमानमिव श्रिया विमलं सांसुभावत्वात् उल्लिखन्तम् इवाम्बरं तदोमलिनसंवेदां
राक्षसिभिः समावृताम् उपवासकृशां दीनां निष्पसन्ति उपवासकृशां निष्पसन्ति पुनः पुनः तदर्श शुक्लपक्षादो चन्द्ररेखां इवामलां मन्तं प्रख्यायं यानेन रूपेण रुचिरप्रभां पिनत्तां धूमजालेन शिखां इव विभावसौ पीदेनैकेन संवीदां कृष्णेन उत्तमवाससा सबंगाम अनलंगाराम विपत्मामिव पत्मिनीं क्रीडितां दुःखसन्तप्तां परिम्लाणां तपस्विनीं ग्रहेण अङ्गारघेनेव पीडितामिव रोहिणीम् अश्रुपूर्णमुखीं दीनां कृशाम् अणसनेन च स्वगद्याणपरां दीनां नित्यं दुःखपरायणां प्रियं जनम् अपश्यन्तीं पश्यन्तीं राक्षसी गणं स्वगणेन मृगिं हीनां स्वगणाभिवृतामिव नीलनागमयाव्यन्या जघनं कदयैकया नीलया नीरदाबाये वनराज्या महीमिव सुखार्थं दुःखसन्तप्तां व्यसनानाम् अघोविदां तां समीक्ष्य विशालाक्षीम् अधिकं मलिनां कृशां तर्कयामास सीदेति कारणरूपपादिभिः प्रियमाणा तदा तेन रक्षसा कामरूपिणा यदा रूपा हि दृष्टा वै तदा रूपेयम् अङ्गना पूर्णचन्द्राणां सुप्तं चारुवृतं चारुवृत्तवयोधरां कुर्वतीं प्रभया देवीं सर्वाविधिविराजसः तां नीलकेशीं बिम्बोष्टिं सुमत्यं सुप्रतिष्ठितां सीतामत्पलासाक्षीं मन्मथस्य दरिं यदा इष्टं सर्वस्य जगतः पूर्णचन्द्रप्रभामिव भूमौ सुतनमासीनां सीतामिव तापसीं निःश्वासबहुलां वीरं बुधकेन्द्रवधूमिव स्वगजालेन महदा विदधेन दाजितिं संसक्तां धूमजालेन शिखामिव विभावसोः तां स्मृतिं इव सन्दिग्धां वृत्तिं निबदितामिव विहतामिव च श्रद्धामाशां प्रतिहतामिव स्वोपसर्गां यदा सिद्धिं बुद्धिं सकुलशामिव अबोधेन आपवादेन कीर्तिं निबदितामिव तामपरोधगदितां रक्षोहरणगर्षिताम् अबलां मृगसापाक्षीं वीक्षमाणां समन्ततः बाष्पाम्बु परिपूर्णेन कृष्णवक्राक्षी वक्ष्मणा वदनेन अप्रसन्नेन निष्पसन्तीं पुनः पुनः मलभङ्गधरां दीनां मण्डनार्थममण्डितां प्रभां नक्षत्रराजस्य पालमेघदिवावृतां तस्य सन्दिधिः बुद्धिर्मुहुत्सीतां निरीक्ष्यतु आम्नायानाम् अयोग्येन विद्यां प्रसिद्धिलामिव दुःखेन बुबुधे सीतं हनुमान् अनलङ्कृतां संस्कारेण यदा हीनां वाचमत्तान्तरं गतां तां समीक्ष्य विशालाक्षीं राजपुत्रीमणिन्दितां तर्कयामास सीदेति कारणरूपपादिभिः वैदेह्यानि चाङ्गेषु राम अन्वकीर्तयत् तानि आभरणजालानि गात्रस्वभिन् अलक्षयत् सुकृतौ कर्णपेष्टौ च दंष्टौ च संस्थितौ मणिविक्रमविचित्राणि हस्तेष्वाभरणानि च श्यामानि शिरयुक्तत्वात् तथा संस्थानवन्ति च तान्येद्वैतानि मन्ये अहं ज्ञानि राम अन्वकीर्तयत् तत्र यान्यबहीनानि तान्यहं नोपलक्षये यान्यस्तः नाबहीनानि तानि मानि न संशयः पीदं खड्गपट्टावं स्त्रस्तं तत्पसदं सुखम् उत्तरीयं नखासक्तं तदा दृष्टं प्लवङ्गमिः भूषणानि विचित्राणि दृष्टानि तरणीतले अणयैवापवित्तानि स्मनवन्ति महान्ति च इदं च गृहीतत्वात् वसनं पृष्ठवत्तरं तदा विनूनं तत्पर्णं तदा यदेतरत् इयं खड्गवर्णाङ्गी रामस्य महिषी प्रिया प्रणष्टापि शरीर्यास्त्यः मनसो न प्रणश्यति यं सा यत्कृते रामश्चतुर्भिः परितप्यते कारण्येन आन्द्रसंस्येन शोकेन मदनेन च स्त्री प्रणष्टेति कारण्यात् आश्रित्य आन्द्रसंस्यतः पत्नी नष्टेति शोकेन प्रियेति मदनेन च अस्य देव्या यदा रूपम् अङ्गप्रत्यङ्गसौष्ठवं रामस्य च यदा रूपं तस्यैकम् असिदेक्षणा अस्य देव्या मनस्तस्मिन् तस्य चास्यां प्रतिष्ठितं येनेयं च स च धर्मात्मा मुहूर्तमपि जीवति दुष्करं कृतवान् रामो हीनो यतनया कृतुः
धारयत्यात्मनो देहं न शोकेन अवसीदति एवं सीतामः तथा दृष्ट्वा हृष्टः पवनसम्भवः जगाम मनसा रामं प्रशंस चदं प्रभुम् इत्याशि श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रायां संहितायां सुन्दरकाण्डे शीतोपलम्बो नाम 15 सर्गः। श्री हरे नमः शरणं ज्ञानिकान्तस्मरणं जय जय राम राम। 16 सर्गः हनुमत् परितापः प्रशस्येतु प्रशस्तव्यां सीतां तं हरिपुङ्गवः गुणाभिरामं रामं च पुनश्चिन्तापरो अभवत्। श्री हरे नमः शरणं ज्ञानिकान्तस्मरणं जय जय राम राम। இதோட 15வது சர்க்கம் வரைக்கும் நம்ம பூர்த்தி பண்ணியிருக்கோம். மேலே உள்ள சர்க்கம்லாம் அடுத்த பகுதியில் நாம் பாராயணம் பண்ணலாம். सीता लक्ष्मण भरत शत्रुघ्न हनुमत समेत श्री रामचंद्र परब्रह्मणे नमः। स्वस्ति प्रजाप्य परिपालयन्तां न्यायेन मार्गेण महिमहिषः को ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि। जय जानकीकान्तस्मरणं जय जय राम राम। गोपिका जीवनस्मरणं गोविंद गोविंद। हर नम पार्वती पदे हर महादेवा सिद्धिविनायक स्वामी की जय। आंजनेय स्वामी की जय। இப்போ பூர்த்தி பண்ணிப்போம். அடுத்த பகுதியில் 16வது சர்க்கம் பாராயணம் பண்ணும். ராம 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 சீதாபதி ராம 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 ராம் ராம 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 ராம் ராம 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 राम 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 राम। श्री राम नाम संगीत की जय।